मध्ये अहं किमपि करोमि किञ्चित् मम सर्वदा मम वाक्यपदीय कालात् इत्यतः प्राक् इति कालात् इति अतः प्राक् तत्र तर्हि उक्तं मया तावत्पर्यन्तम् इदानीं कालविषयः भवति व्याख्यानात् इति भावः इत्यतः प्राक् इति अग्रिमं तेन निर्वृत्तम् इति वयं सूत्रं पश्यामः तेन निर्वृत्तम् इति अर्थे किं भवति आह्निकम् इति शब्दः यदा महाभाष्यम् अस्ति खलु महाभाष्ये अस्ति खलु आह्निकं पस्पशाह्निकम् इत्यादिकम् आम् अह्ना निर्वृत्तम् इति आह्निकं तेन निर्वृत्तम् इति तेन निर्वृत्तं तृतीयान्ताद् निर्वृत्तम् इत्यर्थे ठञ् प्रत्ययः स्यात् इत्यर्थः तृतीयान्तात् पश्यतु अन्नः ष्टकोरेव इति नियमः नटिलोपः तत्र तेन तृतीयान्तात् निर्वृत्तम् इत्यर्थे ठञ् प्रत्ययः स्यात् तत्र आह्निकमिति अन्नष्टखोरेव इति नियमः अस्ति तत्र एकं सूत्रमस्ति तेन कारणेन तत्र टिलोपः न भवति इति अनन्तरं भवन्तः कौमुद्यां पश्यन्तु तत्सर्वं पठितं सूत्रं स्यात् एकवारं पुनः पश्यतु अग्रिमं तर्हि तत्र उदाहरणमस्ति आह्निकम् इति उदाहरणमस्ति आह्निकम् इति आह्निकम् इत्यत्र किं भवति एकदिनेन यत् क्रियते तद् आह्निकम् एकदिनेन अन्ना निर्वृत्तम् अह्ना निर्वृत्तम् इत्यर्थे आह्निकम् इति एकनिमेषः मम एक दूरवाणी आयाति एकनिमेषः